अथ संक्षिप्तरुद्रीपाठः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्म गायत्री त्रिष्टुप् जगत्यनुष्टुप् सह बृहत्तुष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैव इति दूरङ्गमं ज्योतिखान् ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभा विवाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्या नेनीयतेभिः सुभ्रवार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमा तु जायांश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोष्येह भवत् पुनः ततो विखवं व्यक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्ज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रेवायव्यानारण्या ग्राम्याश्च जे तस्माद्ज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीष्णोर्द्यौः समवर्तत पद्भ्यां भूमृतिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यदज्ञन्तन्वानानवध्नन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अधिभ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमयति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थ्रुभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे
श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ओम ओं भू ओं भुवः ओं स्वः ओं नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वाग्गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमना असत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जम्भयः सर्वास जातु धान्योद्धराचिः परासुव असौ च स्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड ईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राख्याय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तुमुभयोराग्न्योर्जाम जास्सते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मानुस्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्त विश्वतः अथौज इकुधिस्तवारे अस्मिन्निधे हितम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय न तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिकः मानस्तोकेतनयै मान आयुखिमानो गोकुमानो अस्वैखुरीरिकः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ओम स्वः ओम भुवः ओम भूः हरिः ओम त्र्यंबकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः हरिः ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्र आभुवदूती सदा वृतः सखा कया सचिष्टया वृता कस्त्वा सत्योमदा नाम गुंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां सतं भवाश्यूतिभिः कया त्वन्न ऊत्याभिप्रबन्धसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्परजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकृतद्देवः परजन्यो अभिवरेखतु अहानि संभवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिद्रा सोमा सुविताय संजोः सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षरानि वेसनी जच्छानः सर्वसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातनः महीरणाय चक्षसे जो वह शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोचशियाय जिन्वथ आपो जन जथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम्
मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्ष्यामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्जिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन्नस्त्वतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप औषधयः सन्तु दुर्मित्र्या तस्मै सन्तु जो अस्मान् द्वेष्टियं च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम सरदः सतं जीवेम सरदः सतगुं शृणुयाम सरदः सतं पब्रवाम सरदः सतमदीनाः श्याम सरदः सतं भूयश्च सरदः सतात् हरि ओम स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय औषधीकुपयो दिव्यं तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थैस्तो विष्णोः शूरशि विष्णो ध्रुवोषि वैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवष्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुखे नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव शवितर्दुरितानि पराशुव जद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानां गुंग्रसो यस्साम सर्वेखां मे वैनमेतद्वेदानां गुंग्रसेनाभिखिञ्चति हरि ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत् अनुष्टुप् पंक्त्या सह बृहत्तुष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्च चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सछन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैव इति दूरङ्गमं ज्योतिखान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किंचन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभा विवाराः
यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्या नेनीयतेभिः सुभ्रिवार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिगुं सर्वतः स्मृत्वात् अतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमा तु जायांश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोष्येहा भवत्पुनः ततो विख्वं व्यक्रामस्सासनानसने अभि ततो विराड जायत विराजो अधिपूरुखः स जातो अत्यरिच्य तपश्चात् भूमिमथो पुरः तस्माद्ज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रेवायव्यानारण्या ग्राम्याश्च जे तस्माद्ज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजस्तजे यत्पुरुखं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं श्रीष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृतिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदज्ञन्तन्वानानवध्नन् पुरुखं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमयति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्त्रिभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मण जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश पत्न्यां बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ॐ ॐ भू ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वाग्गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जं भयः सर्वास जातु धान्योद्धराचिः परासुव असौ च स्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड ईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तुमुभयोराग्न्योर्जाम् जास्सते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मानुस्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्त विश्वतः अथौज इकुधिस्तवारे अस्मिन् निधे हितम्
अवतत्य धनुष्टगुं सहस्राक्ष सते खुदे निसीर्य सल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय न तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिकः मानस्तोकेतनयै मान आयुखिमानो गोकुमानो अस्वैखुरीरिकः मानो वीरानुद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ओम स्वः ओम भुवः ओम भूः हरिः ओम त्र्यंबकं जजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं जजामहे सुगंधिं पतिवेदनम् उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः हरिः ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्र आभुवदूती सदा वृतः सखा कया सचिष्टया वृता कस्त्वा सत्योमदानाम गुंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां सतं भवाश्युतिभिः कया त्वन्न ऊत्या विप्रबन्धसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्परजमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकृतद्देवः परजन्यो अभिवरेखतु अहानि संभवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिन्द्रा सोमा सुविताय संजोः सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः श्योना पृथिविनो भवानिक्षरानि वेसनी गच्छानः सर्वसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातनः महीरणाय चक्षसे जो वह शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोचशियाय जिन्वथ आपो जनजथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुका सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुका सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुका समीक्ष्यामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्जिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप औषधयः सन्तु दुर्मित्रिया तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम सरदः सतं जीवेम सरदः सतगुं शृणुयाम सरदः सतं पब्रवाम सरदः सतमदीनाः श्याम सरदः सतं भूयश्च सरदः सतात् हरिः ओम स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय औषधीकुपयो दिव्यं तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरशि विष्णो ध्रुवोषि वैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवष्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः
कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों ॐ शिवो नामाशिष्वदितिस्ते पिता नमस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुखे नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव शवितर्दुरितानि पराशुव यद्भद्रं तन्नयाशुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकवेदानां गुङ्ग्रसो यस्साम सर्वेखां मे वैनमेतद्वेदानां गुङ्ग्रसेनाभिखिञ्चति हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् सह बृहत्तुष्णिहा ककुप्सूचिभिः संयन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः सह छन्दसयावृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदिश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैव इति दूरङ्गमं ज्योतिखान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतश्च ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभा विवाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुख्या नेनीयतेभिः सुभृवार्जिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतः स्मृत्वा तिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं हुतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमा तु जायांश्च पुरुषः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोष्येहा भवत्पुनः ततो विख्वं व्यक्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मादज्ञा सर्वहुतः संभृतं प्रखदाज्यं पशुस्ताश्चक्रेवायव्यानारण्या ग्राम्याश्च जे तस्मादज्ञा सर्वहुतरिचः सामानि जग्गिरे छन्दागुंसि जग्गिरे तस्माद्यजुस्तस्माद्दजायत तस्मादस्वा अजायन्त जे केचो भयादतः गावोह जग्गिरे तस्मात् जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च जे यत्पुरुषं व्यदधुः कतिधाभ्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत
नाभ्या आसीदन्तरिक्षगुंशीष्णोर्द्यौहौ समवर्तत पद्भ्यां भूमृतिशः श्रोत्रा तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोषासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा जदग्यन्तन्वानानवध्नन् पुरुखं पशुम् जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाविदधद्रूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वाति मृत्युमयति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थ्रुभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मण जनयन्तो देवा अग्रे तदब्रुवन् जस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश पत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ओम ओम भू ओम भुवः ओम स्वः ओम नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकसीः जामिखुङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुर्माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वाग्गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमना असत अद्यवोचदधिवक्ता प्रथमो देव्योऽभिकक अहिश्च सर्वाञ्जम्भयः सर्वास जातु धान्योद्धराचिः परासुव असौ च स्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैखा गुंहेड ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राख्याय मीलुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तुमुभयोराग्न्योर्जाम् जास्सते हस्त इखवः पराता भगवो वप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेसन्यस्य जा इखव आभुरस्य निखङ्गदिः जाते हे त्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मानुस्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणुक्त विश्वतः अथौज इकुधिस्तवारे अस्मिन्निधे हितम् अवतत्य धनुष्टगुं सहस्राक्ष सते खुदे निसीर्य सल्यानां मुखा शिवो नः सुमनाभव नमस्त आयुधाया न तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुतमानोक्षितं मानो बधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररेरिकः मानस्तोकेतनयै मान आयुखिमानो गोकुमानो अस्वैखुरीरिकः मानो वीरानिद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ओम स्वः ओम भुवः ओम भूः हरिः ओम त्र्यंबकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ओम त्र्यंबकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनान् दितो मुक्षीयमामुतः हरिः ओम ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् कया नश्चित्र आभुवदूती सदा वृतः सखा कया सचिष्टया वृता कस्त्वा सत्योमदानाम गुंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु अभीखुणः सखीनामविता जरित्रिणां सतं भवाश्यूतिभिः कया त्वन्न ऊत्याभिप्रबन्धसे वृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति
सन्नो अस्तु द्विपदे सञ्चतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवत्पर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागुं सन्नस्तपतु सूर्यः सन्नः कनिकृतद्देवः पर्जन्यो अभिवरेखतु अहानि संभवन्तु नः सगुं रात्रिः प्रतिधीयताम् सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रापूखणा वाजसातौ शमिद्रा सोमा सुविताय संजोः सन्नो देवी रविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथिविनो भवानिक्षरानि वेसनी जच्छानः सर्वसप्रथाः आपो हिष्टामयो भुवस्तान ऊर्जे दधातनः महीरणाय चक्षसे जो वह शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोचशियाय जिन्वथ आपो जन जथा चनः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुका सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुका सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुका समीक्ष्यामहे धृते द्रिगुंहमा जोक्ते सन्दृशजीव्या संजोक्ते सन्दृशजीव्या सम्म नमस्ते हरसे सोचिखे नमस्ते अस्त्वर्जिखे अन्यास्ते अस्पत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन्नस्त्वतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप औषधयः सन्तु दुर्मित्रिया तस्मै सन्तु जो अस्मान् द्वेष्टियञ्च वयं द्विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतात् हरि ओम स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पय औषधीकुपयो दिव्यं तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् ओम विष्णोरराटमशि विष्णोः स्नप्थेस्तो विष्णोः शूरशि विष्णो ध्रुवोषि वैष्णवमशि विष्णवे त्वा ओम अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवष्यमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम ओम शिवो नामा शिश्वदितिस्ते पिता नमस्ते अस्तु मामा हि गुंसेः निवर्तयाम्यायुखे नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव शवितर्दुरितानि पराशुव यद्भद्रं तन्नयाशुव ओम द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तियोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम सर्वेखां वा एकवेदानां गुंग्रसो यस्साम सर्वेखां मय्यवैनमेतद्वेदानां गुंग्रसेनाभिखिञ्चति ओम शान्तिः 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 सुशान्तिर्भवतु सर्वा अरिष्ट सुशान्तिर्भवतु नमः पार्वतीपतये हर हर महादेव यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत्
तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्करमहारुद्रः प्रीयतां न मम। श्री सांब सदाशिवार्पणमस्तु। हर हर महादेव।